गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिश्चेदतारणम् श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योधावादित्यः परमपुरुषस्त्वमेव रुद्रो देवता अग्निक्रतुजरमायाविष्टकाया गुंसकरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः मयो भवेद दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः मयस्कराय च विरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः शिवतराय च सर्वब्रह्मात्मने करतलकरपुष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च वर्षपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट् मयस्कराय च निरूढपशुबन्धात्मने कवचाय हम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् शिवतराय च सर्वज्ञत्वात्मने अस्त्राय फट् ऊर्ध्वस्वरोमितदिग्बन्धः स्थानम् आपाताडनभस्मलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवाङ्गामृतैः ध्यायेदीक्षितसिद्धये ध्रुवपदं शिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुता भासमाना भुजङ्गैः कण्ठे कालाष्टपद्राष्टलितशशिकलाश्चन्दकोलन्दहस्राः त्र्यक्षारुद्राक्षमालासुरतमूर्तिसेनाः मुद्राश्रेयप्रकटितविभाप्रयच्छन्तु सौख्यम्। नमस्ते रुद्रमन्यमभुवोऽघण्टवे नमः। नमस्ते अस्तु धन्मने बाहुभ्यामपदे नमः। या कञ्चः शिवनमाशिवं भगवते धनुः शिवाचरम्याया भवतया न रुद्रमुदया या ते रुद्रशिवा धनुर्घोरा पापकाशिनी भयानस्तनुभाषन्तमया गिरिशन्ताभिजागसी यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गे त्वदाङ्गुरुमाहिगुं श्रीपुरुषं जगत् शिवेन वचसा त्वागिरिशाक्षावदामसि यथा नः सर्वमिज्जगदयक्ष्मकुं सुमना असत् अध्यवोजदधिभक्ता प्रथमो दैव्याभिषद अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्तु मङ्गलः ये क्षेमागुं रुद्रा अभितो दीक्षुश्रुता सहस्रशो वैशागुम्भेन यीमहे असंयो भगवतीनीलग्रीवो विलोहितः उदयनं गोपादृशन्नदृशन्नुदहार्यः उदयनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेघुषे अधो ये अस्य सत्त्वानोऽहं तेभ्यो गणं नमः प्रमञ्चनं नरस्त्वमभयो रात्रियोर्याम् या
नमस्ते अस्मायुधायानातसाय धृष्णवे शुभाभ्यामुदते नमो बाहुभ्यां तवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्युधिष्ठतः अधो यैषुधिष्ठभारे अस्मन् निधेहितम् नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये द्विजाञ्चपदये नमो नमो वृत्तेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः स्वस्तिञ्जराय श्रीमते पतीनां पदये नमो नमो भद्रजाय विद्याधिनेन्नानां पदये नमो नमो हरिकेशाय पवीतिने पुष्टानां पदये नमो नमो भगवद्गीतेभ्यां पदये नमो नमो रुद्राय बकाविने क्षेत्राणां पदये नमो नमः सूताय हंसाय वनानां पदये नमो नमो रोहिताय पदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय दक्षाणां पदये नमो नमो भवन्तये वारिवसिकाय उषधीनां पदये नमो नमः पुष्पेभ्योजाय खण्डयते भक्तीनां पदये नमो नमः कृत्स्नवीताय धावते सप्तनां पदये नमः सहमानाय निव्याजन आव्यासिनीनां पदये नमो नमः कुरुभाय निषङ्गिणे सेनानां पदये नमो नमो निषङ्गिण युजते पुष्पराणां पदये नमो नमो वन्दते परिवन्दते सायूनां पदये नमो नमो निजेतते परिचरायान्यानां पदये नमो नमः श्रुकादिभ्यो जिघागुं सद्भ्यो विष्णुनां पदये नमो नमो शिवध्वानसंजघ्रप्रवृन्तानां पदये नमो नमः विष्णुदिने गिरिजराय पुरुञ्जानां पदये नमो नमः गिरवद्भ्योरम्भामिभ्यश्च वो नमो नमः आगन्वानेभ्यः प्रतिष्ठानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विष्णुभ्यश्च वो नमो नमो शब्भ्यो विष्णुभ्यश्च वो नमो नमः आदिभ्यश्च यानेभ्यश्च वो नमो नमः स्वमध्याभ्यश्च वो नमो नमः ष्टभ्यो नामभ्यश्च वो नमो